श्रीं वैश्रवणाय लक्ष्मी मातापेक्षया त्वां ध्यानम् इति मता धनं पुर्या नमो नमः श्रीं वैश्रवणाय लक्ष्मी मातापेक्षया इति मता धनं पुर्या नमो नमः श्रीं वैश्रवणाय लक्ष्मी माता पेक्षया त्वां ध्यानम् इति मता धनं पुर्या नमो श्रवणाय लक्ष्मी मातापेक्षया त्वां ध्यानम् इति मता धनं पुर्या नमो श्रवणाय लक्ष्मी मातापेक्षया त्वां ध्यानम् इति मता धनं पुर्या नमो श्रवणाय लक्ष्मी मातापेक्षया त्वां ध्यानम् इति मता धनं पुर्या नमो श्रवणाय लक्ष्मी मातापेक्षया त्वां ध्यानम् इति मता धनं पुर्या नमो श्रवणाय लक्ष्मी मातापेक्षया त्वां ध्यानम् इति मता धनं पुर्या नमो नमः
श्रवणाय लक्ष्मी मातापेक्षया त्वां ध्यानम् इति मता धनं पुर्या नमो श्रवणाय लक्ष्मी मातापेक्षया त्वां ध्यानम् इति मता धनं पुर्या नमो श्रवणाय लक्ष्मी मातापेक्षया त्वां ध्यानम् इति मता धनं पुर्या नमो श्रवणाय लक्ष्मी मातापेक्षया त्वां ध्यानम् इति मता धनं पुर्या नमो श्रवणाय लक्ष्मी मातापेक्षया त्वां ध्यानम् इति मता धनं पुर्या नमो श्रवणाय लक्ष्मी मातापेक्षया त्वां ध्यानम् इति मता धनं पुर्या नमो श्रवणाय लक्ष्मी मातापेक्षया त्वां ध्यानम् इति मता धनं पुर्या नमो श्रवणाय लक्ष्मी मातापेक्षया त्वां ध्यानम् इति मता धनं पुर्या नमो Thank you.
श्रवणाय लक्ष्मी मातापेक्षया त्वां ध्यानम् इति मता धनं पुर्या नमो श्रीं वैश्रवणाय लक्ष्मी मातापेक्षया त्वां ध्यानम् इति मता धनं पुर्या नमो श्रवणाय लक्ष्मी मातापेक्षया त्वां ध्यानम् इति मता धनं पुर्या नमो श्रवणाय लक्ष्मी मातापेक्षया त्वां ध्यानम् इति मता धनं पुर्या नमो श्रवणाय लक्ष्मी मातापेक्षया त्वां ध्यानम् इति मता धनं पुर्या नमो श्रवणाय लक्ष्मी मातापेक्षया त्वां ध्यानम् इति मता धनं पुर्या नमो श्रवणाय लक्ष्मी मातापेक्षया त्वां ध्यानम् इति मता धनं पुर्या नमो श्रवणाय लक्ष्मी मातापेक्षया त्वां ध्यानम् इति मता धनं पुर्या नमो
श्रवणाय लक्ष्मी मातापेक्षया त्वां ध्यानम् इति मता धनं पुर्या नमो श्रवणाय लक्ष्मी मातापेक्षया त्वां ध्यानम् इति मता धनं पुर्या नमो श्रवणाय लक्ष्मी मातापेक्षया त्वां ध्यानम् इति मता धनं पुर्या नमो श्रवणाय लक्ष्मी मातापेक्षया त्वां ध्यानम् इति मता धनं पुर्या नमो श्रवणाय लक्ष्मी मातापेक्षया त्वां ध्यानम् इति मता धनं पुर्या नमो श्रवणाय लक्ष्मी मातापेक्षया त्वां ध्यानम् इति मता धनं पुर्या नमो श्रवणाय लक्ष्मी मातापेक्षया त्वां ध्यानम् इति मता धनं पुर्या नमो श्रवणाय लक्ष्मी मातापेक्षया त्वां ध्यानम् इति मता धनं पुर्या नमो
श्रवणाय लक्ष्मी मातापेक्षया त्वां ध्यानम् इति मता धनं पुरया नमो श्रवणाय लक्ष्मी मातापेक्षया त्वां ध्यानम् इति मता धनं पुरया नमो श्रवणाय लक्ष्मी मातापेक्षया त्वां ध्यानम् इति मता धनं पुरया नमो श्रवणाय लक्ष्मी मातापेक्षया त्वां ध्यानम् इति मता धनं पुरया नमो श्रवणाय लक्ष्मी मातापेक्षया त्वां ध्यानम् इति मता धनं पुरया नमो श्रवणाय लक्ष्मी मातापेक्षया त्वां ध्यानम् इति मता धनं पुरया नमो श्रवणाय लक्ष्मी मातापेक्षया त्वां ध्यानम् इति मता धनं पुरया नमो श्रवणाय लक्ष्मी मातापेक्षया त्वां ध्यानम् इति मता धनं पुरया नमो
श्रवणाय लक्ष्मी मातापेक्षया त्वां ध्यानम् इति मता धनं पुरया नमो श्रवणाय लक्ष्मी मातापेक्षया त्वां ध्यानम् इति मता धनं पुरया नमो श्रवणाय लक्ष्मी मातापेक्षया त्वां ध्यानम् इति मता धनं पुरया नमो श्रवणाय लक्ष्मी मातापेक्षया त्वां ध्यानम् इति मता धनं पुरया नमो श्रवणाय लक्ष्मी मातापेक्षया त्वां ध्यानम् इति मता धनं पुरया नमो श्रवणाय लक्ष्मी मातापेक्षया त्वां ध्यानम् इति मता धनं पुरया नमो श्रवणाय लक्ष्मी मातापेक्षया त्वां ध्यानम् इति मता धनं पुरया नमो श्रवणाय लक्ष्मी मातापेक्षया त्वां ध्यानम् इति मता धनं पुरया नमो
नारायण लक्ष्मी मातापेक्षया त्वां ध्यानम् इति मता धनं पुरया नमो श्रवणाय लक्ष्मी मातापेक्षया त्वां ध्यानम् इति मता धनं पुरया नमो श्रवणाय लक्ष्मी मातापेक्षया त्वां ध्यानम् इति मता धनं पुरया नमो श्रवणाय लक्ष्मी मातापेक्षया त्वां ध्यानम् इति मता धनं पुरया नमो श्रवणाय लक्ष्मी मातापेक्षया त्वां ध्यानम् इति मता धनं पुरया नमो श्रवणाय लक्ष्मी मातापेक्षया त्वां ध्यानम् इति मता धनं पुरया नमो श्रवणाय लक्ष्मी मातापेक्षया त्वां ध्यानम् इति मता धनं पुरया नमो श्रवणाय लक्ष्मी मातापेक्षया त्वां ध्यानम् इति मता धनं पुरया नमो
श्रीं वैष्णवाय लक्ष्मी मातापेक्षया त्वां ध्यानम् इति मता धनं पुर्या नमो श्रीं वैष्णवाय लक्ष्मी मातापेक्षया त्वां ध्यानम् इति मता धनं पुर्या नमो श्रवणाय लक्ष्मी मातापेक्षया त्वां ध्यानम् इति मता धनं पुर्या नमो श्रवणाय लक्ष्मी मातापेक्षया त्वां ध्यानम् इति मता धनं पुर्या नमो श्रवणाय लक्ष्मी मातापेक्षया त्वां ध्यानम् इति मता धनं पुर्या नमो श्रवणाय लक्ष्मी मातापेक्षया त्वां ध्यानम् इति मता धनं पुर्या नमो श्रवणाय लक्ष्मी मातापेक्षया त्वां ध्यानम् इति मता धनं पुर्या नमो श्रवणाय लक्ष्मी मातापेक्षया त्वां ध्यानम् इति मता धनं पुर्या
नमो नमः। ॐ श्रीं वैष्णवाय लक्ष्मी मातापेक्षया इति मता धनं पुर्या नमो नमः। ॐ श्रीं वैष्णवाय लक्ष्मी माता पेक्षया त्वां ध्यानम् इति मता धनं पुर्या नमो नमः। श्रवणाय लक्ष्मी माता पेक्षया त्वां ध्यानम् इति मता धनं पुर्या नमो श्रवणाय लक्ष्मी माता पेक्षया त्वां ध्यानम् इति मता धनं पुर्या नमो श्रवणाय लक्ष्मी माता पेक्षया त्वां ध्यानम् इति मता धनं पुर्या नमो श्रवणाय लक्ष्मी माता पेक्षया त्वां ध्यानम् इति मता धनं पुर्या नमो श्रवणाय लक्ष्मी माता पेक्षया त्वां ध्यानम् इति मता धनं पुर्या नमो श्रवणाय लक्ष्मी माता पेक्षया त्वां ध्यानम् इति
मता धनं पुर्या नमो नमः। श्रीं वैष्णवनाय लक्ष्मी मातापेक्षया इति मता धनं पुर्या नमो नमः। ॐ श्रीं वैष्णवनाय लक्ष्मी माता पेक्षया त्वां ध्यानम् इति मता धनं पुर्या नमो श्रवणाय लक्ष्मी मातापेक्षया त्वां ध्यानम् इति मता धनं पुर्या नमो श्रवणाय लक्ष्मी मातापेक्षया त्वां ध्यानम् इति मता धनं पुर्या नमो श्रवणाय लक्ष्मी मातापेक्षया त्वां ध्यानम् इति मता धनं पुर्या नमो श्रवणाय लक्ष्मी मातापेक्षया त्वां ध्यानम् इति मता धनं पुर्या नमो श्रवणाय लक्ष्मी मातापेक्षया त्वां ध्यानम् इति मता धनं पुर्या नमो श्रवणाय लक्ष्मी मातापेक्षया
इति मता धनं पुर्या नमो श्रवणाय लक्ष्मी मातापेक्षया त्वां ध्यानम् इति मता धनं पुर्या नमो श्रवणाय लक्ष्मी मातापेक्षया त्वां ध्यानम् इति मता धनं पुर्या नमो श्रवणाय लक्ष्मी मातापेक्षया त्वां ध्यानम् इति मता धनं पुर्या नमो श्रवणाय लक्ष्मी मातापेक्षया त्वां ध्यानम् इति मता धनं पुर्या नमो श्रवणाय लक्ष्मी मातापेक्षया त्वां ध्यानम् इति मता धनं पुर्या नमो श्रवणाय लक्ष्मी मातापेक्षया त्वां ध्यानम् इति मता धनं पुर्या नमो श्रवणाय लक्ष्मी मातापेक्षया त्वां ध्यानम् इति मता धनं पुर्या नमो श्रवणाय लक्ष्मी मातापेक्षया
इति मता धनं पुर्या नमो नमः। श्रीं वैष्णवाय लक्ष्मी मातापेक्षया त्वां ध्यानम् इति मता धनं पुर्या नमो श्रवणाय लक्ष्मी मातापेक्षया त्वां ध्यानम् इति मता धनं पुर्या नमो श्रवणाय लक्ष्मी मातापेक्षया त्वां ध्यानम् इति मता धनं पुर्या नमो श्रवणाय लक्ष्मी मातापेक्षया त्वां ध्यानम् इति मता धनं पुर्या नमो श्रवणाय लक्ष्मी मातापेक्षया त्वां ध्यानम् इति मता धनं पुर्या नमो श्रवणाय लक्ष्मी मातापेक्षया त्वां ध्यानम् इति मता धनं पुर्या नमो श्रवणाय लक्ष्मी मातापेक्षया त्वां ध्यानम् इति मता धनं पुर्या नमो श्रवणाय लक्ष्मी मातापेक्षया
इति मता धनं पुर्या नमो नमः। श्रीं वैश्रवणाय लक्ष्मी मातापेक्षया त्वां ध्यानं इति मता धनं पुर्या नमो श्रवणाय लक्ष्मी मातापेक्षया त्वां ध्यानं इति मता धनं पुर्या नमो श्रवणाय लक्ष्मी मातापेक्षया त्वां ध्यानं इति मता धनं पुर्या नमो श्रवणाय लक्ष्मी मातापेक्षया त्वां ध्यानं इति मता धनं पुर्या नमो श्रवणाय लक्ष्मी मातापेक्षया त्वां ध्यानं इति मता धनं पुर्या नमो श्रवणाय लक्ष्मी मातापेक्षया त्वां ध्यानं इति मता धनं पुर्या नमो श्रवणाय लक्ष्मी मातापेक्षया त्वां ध्यानं इति मता धनं पुर्या नमो श्रवणाय लक्ष्मी मातापेक्षया
त्वां ध्यानम् इति मता धनं पुर्या नमो नमः। श्रीं वैश्रवणाय लक्ष्मी मातापेक्षया त्वां ध्यानम् इति मता धनं पुर्या नमो नमः। श्रीं वैश्रवणाय लक्ष्मी मातापेक्षया त्वां ध्यानम् इति मता धनं पुर्या नमो नमः। श्रीं वैश्रवणाय लक्ष्मी मातापेक्षया त्वां ध्यानम् इति मता धनं पुर्या नमो नमः। श्रीं वैश्रवणाय लक्ष्मी मातापेक्षया त्वां ध्यानम् इति मता धनं पुर्या नमो नमः।